श्रीशनि सहस्रनाम स्तोत्रम् ध्यानम्। चापासनो गृध्रधरस्तु नीलः प्रत्यङ्मुखः काश्यपगोत्रजातः शशूलचापेषु गदाधरोऽभ्यात् सौराष्ट्रदेशप्रभवश्च सौरिः। नीलाम्बरो नीलवपुः किरीटी गृध्रासनस्थो विकृताननश्च केयूरहारादिविभूषिताङ्गः सदास्तु मे मन्दगतिः प्रसन्नः। ॐ अमिताभास्यगहरः अशेषदुरितापहः अघोररूपो अतिदीर्घकायो अशेषभयानकः अनन्तो अन्नदाता अश्वत्थमूलजपप्रियः अतिसम्पत्प्रदो मोघः अन्यस्तुत्या प्रकोपितः अपराजितो अद्वितीयः अतितेजोभयप्रदः अष्टमस्थोऽञ्जननिभः अखिलात्मार्कनन्दनः अतिदारुण अक्षोभ्यः अप्सरोभिः प्रपूजितः अभीष्टफलदोरिष्ट मथनोमरपूजितः अनुग्राह्यो अप्रमेय पराक्रमविभीषणः असाध्ययोगो अखिल दोषघ्नः अपराकृतः अप्रमेयो अतिसुखदः अमराधिपपूजितः अवलोकात् सर्वनाशः अश्वत्थामधुरायुधः अपराधसहिष्णुश्च अश्वत्थामसुपूजितः अनन्तपुण्यफलदो अतृप्तोऽतिबलोऽपि च अवलोकात् सर्ववन्द्यः अक्षीणकरुणानिधिः अविद्यामूलनाशश्च अक्षयफलदायकः आनन्दपरिपूर्णश्च आयुष्कारक एव च आश्रितेष्टार्थवर्धः आधिव्याधिहरोऽपि च आनन्दमय आनन्दकरो आयुधधारकः आत्मचक्राधिकारी च आत्मस्तुत्यपरायणः आयुष्करो आनुपूर्व्यः आत्मा यत्तजगत्त्रयः आत्मनामजपप्रीतः आत्माधिकफलप्रदः आदित्यसम्भवो आर्ति भञ्जनो आत्मरक्षकः आपद्बान्धव आनन्द रूपो आयुः प्रदोऽपि च आकर्णपूर्णचापश्च आत्मोदिष्टदुजप्रदः आनुकूल्यो आत्मरूप प्रतिमादानसुप्रियः आत्मा रामो आदिदेवो आपन्नार्तिविनाशनः इन्दिरार्चितपादश्च इन्द्रभोगफलप्रदः इन्द्रदेवस्वरूपश्च इष्टेष्टवरदायकः इष्टापूर्तिप्रद इन्दुमतीष्टवरदायकः इन्दिरारमणप्रीत इन्द्रवंशनृपार्चितः ईहामुत्रेष्टफल इद इन्दिरारमणार्चितः ईद्रिय ईश्वरप्रीत ईषणात्रयवर्जितः उमास्वरूप उद्बोध्य उशना उत्सवप्रियः उमादेव्यार्चनप्रीत उच्चस्थोच्चफलप्रदः उरुप्रकाश उच्चस्थ योगद उरुपराक्रमः ऊर्ध्वलोकादिसञ्चारी ऊर्ध्वलोकादिनायकः ऊर्जस्वनी ऊनपादश्च ऋकाराक्षरपूजितः ऋषिप्रोक्तपुराणज्ञ ऋषिभिः परिपूजितः ऋग्वेदवन्द्यऋग्रूपी ऋजुमार्गप्रवर्तकः लुल्लितोद्धारको लूत भावपाशप्रभञ्जनः लूकाररूपको लब्ध धर्ममार्गप्रवर्तकः एकाधिपत्यसाम्राज्य प्रद एनौघनाशनः एकपाद्येक एकोन विंशतिमासभुक्तिदः एकोनविंशतिवर्षदश एणाङ्कपूजितः ऐश्वर्यफल ऐन्द्र ऐरावतसुपूजितः ओङ्कारजपसुप्रीत ओङ्कारपरिपूजितः ओङ्कारबीज औदार्य हस्त औन्नत्यदायकः औदार्यगुण औदार्य शील औषधकारकः करपङ्कजसन्नद्ध धनुश्च करुणानिधिः कालः कठिनचित्तश्च कालमेघसमप्रभः किरीटिः कर्मकृत्कार यिताकालसहोदरः कालाम्बरः काकवाहः कर्मठः काश्यपान्वयः
कालचक्रप्रभेदी च कालरूपी च कारणः कारिमूर्तिः कालभर्ता किरीटमुकुटोज्ज्वलः कार्यकारणकालज्ञः काञ्चनाभरथान्वितः कालनष्टः क्रोधरूपः करालीकृष्णकेतनः कालात्मा कालकर्ता च कृतान्तः कृष्णगोप्रियः कालाग्निरुद्ररूपश्च काश्यपात्मजसम्भवः कृष्णवर्णः यश्चैव कृष्णगोक्षीरसुप्रियः कृष्णगोघृतसुप्रीतः कृष्णगोदधिसुप्रियः कृष्णगावैकचित्तश्च कृष्णगोदानसुप्रियः कृष्णगोदत्तहृदयः कृष्णगोरक्षणप्रियः कृष्णगोग्रासचित्तस्य सर्वपीडानिवारकः कृष्णगोदानशान्तस्य सर्वशान्तिफलप्रदः कृष्णगोस्नानकामस्य गङ्गास्नानफलप्रदः कृष्णगोरक्षणस्यासु सर्वाभीष्टफलप्रदः कृष्णगावप्रियश्चैव कपिलापशुसुप्रियः कपिलाक्षीरपानस्य सोमपानफलप्रदः कपिलादानसुप्रीतः कपिलाज्यहुतप्रियः कृष्णश्च कृत्तिकान्तस्थः कृष्णगोवत्ससुप्रियः कृष्णमाल्याम्बरधरः कृष्णवर्णतनूरुहः कृष्णकेतुः कृष्णदेहः कृष्णाम्बरप्रियः क्रूरचेष्टः क्रूरभावः क्रूरदंष्ट्रः कुरूपि च कमलापतिसंसेव्यः कमलोद्भवपूजितः कामितार्थप्रदः कामधेनुपूजनसुप्रियः कामधेनुसमाराध्यः कृपायुषविवर्धनः कामधेन्वैकचित्तश्च कृपराजसुपूजितः कामदोग्धा च क्रुद्धश्च कुरुवंशसुपूजितः कृष्णाङ्गमहिषीदोग्धा कृष्णेन कृतपूजनः कृष्णाङ्गमहिषीदान प्रियः कोडस्थ एव च कृष्णाङ्गमहिषीदान लोलुपः कामपूजितः क्रूरावलोकनात् सर्वनाशः कृष्णाङ्गदप्रियः खद्योतः खण्डनः खड्गधरः खेचरपूजितः खरांशुतनयश्चैव खगानां पतिवाहनः गोसेवासक्तहृदयो गोचरस्थानदोषहृत् गृहरास्याधिपश्चैव गृहराजमहाबलः गृध्रवाहो गृहपतिर्गोचरोगानलोलुपः घोरो घर्मो घनतमा घर्मी घनकृपान्वितः घननीलाम्बरधरो गान्धिवर्णसुसङ्गितः चक्रवर्तिसमाराध्यश्चन्द्रमत्या समर्चितः चन्द्रमत्यार्तिहारी च चराचरसुखप्रदः चतुर्भुजश्चापहस्तश्चराचरहितप्रदः छायापुत्रश्छत्रधरश्छायादेवीसुतस्तथा जयप्रदो जगन्नीलो जपतां सर्वसिद्धिदः जपविध्वस्तविमुखो जम्भारिपरिपूजितः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगत्त्रयप्रकुपितो जगत्त्राणपरायणः जयो जयप्रदश्चैव जगदानन्दकारकः ज्योतिश्च ज्योतिषां श्रेष्ठो ज्योतिःशास्त्रप्रवर्तकः झर्झरीकृतदेहश्च झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः ज्ञानप्रबोधकश्चैव ज्ञानदृष्ट्यावलोकितः टङ्किताखिललोकश्च टङ्कितैनस्तमोरविः टङ्कारकारकश्चैव टङ्कृतोटाम्भदप्रियः ठकारमयसर्वस्वष्ठकारकृतपूजितः ढक्कावाद्यप्रीतिकरो डमड्डमरुकप्रियः डम्बरप्रभवो डम्भो ढक्कानादप्रियङ्करः डाकनीशाकनीभूत सर्वोपद्रवकारकः डाकनीशाकनीभूत सर्वोपद्रवनाशकः ढकाररूपो ढाम्भिको ढकारजपसुप्रियः ढकारमयमन्त्रार्थो ढकारैकशिरोमणिः ढकारवचनानन्दो ढकारकरुणामयः ढकारमयसर्वस्वो ढकारैकपरायणः तर्जनीधृतमुद्रश्च तपसां फलदायकः त्रिविक्रमनुतश्चैव त्रयीमयवपुर्धरः तपस्वी तपसा दग्ध
देहस्ताम्राधरस्तथा त्रिकालवेदितव्यश्च त्रिकालमतितोषितः तुलोच्चयत्रास्करस्तिलतैलप्रियस्तथा तिलान्नसन्तुष्टमनास्तिलदानप्रियस्तथा तिलभक्ष्यप्रियश्चैव तिलचूर्णप्रियस्तथा तिलखण्डप्रियश्चैव तिलापूपप्रियस्तथा तिलहोमप्रियश्चैव तापत्रयनिवारकः तिलतर्पणसन्तुष्टस्तिलतैलान्नतोषितः तिलैकदत्तहृदयस्तेजस्वी तेजसान्निधिः तेजसादित्यसङ्काशस्तेजोमयवपुर्धरः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः तुष्टिदस्तुष्टिकृत्तीक्ष्णस्त्रिमूर्तिस्त्रिगुणात्मकः तिलदीपप्रियश्चैव तस्य पीडानिवारकः तिलोत्तमामेनकादिनर्तनप्रिय एव च त्रिभागमष्टवर्गश्च स्थूलरोमा स्थिरस्तथा स्थितस्थायिस्थापकश्च स्थूलसूक्ष्मप्रदर्शकः दशरथार्चितपादश्च दशरथस्तोत्रतोषितः दशरथप्रार्थनाक्लिप्त दुर्भिक्षविनिवारकः दशरथप्रार्थनाक्लिप्त वरद्वयप्रदायकः दशरथस्वात्मदर्शी च दशरथाभीष्टदायकः दोर्भिर्धनुर्धरश्चैव दीर्घमश्रुजटाधरः दशरथस्तोत्रवरदो दशरथाभीप्सितप्रदः दशरथस्तोत्रसन्तुष्टो दशरथेन सुपूजितः द्वादशाष्टमजन्मस्थो देवपुङ्गवपूजितः देवदानवदर्पघ्नो दिनं प्रतिमुनिस्तुतः द्वादशस्थो द्वादशात्मा सुतो द्वादशनामभृत् द्वितीयस्थो द्वादशार्क सुनुर्दैवज्ञपूजितः दैवज्ञचित्तवासी च दमयन्त्या सुपूजितः द्वादशाब्दं तु दुर्भिक्षकारी दुःस्वप्ननाशनः दुराराध्यो दुराधर्षो दमयन्तीवरप्रदः दुष्टदूरो दुराचार समनो दोषवर्जितः दुःसहो दोषहन्ता च दुर्लभो दुर्गमस्तथा दुःखप्रदो दुःखहन्ता दीप्तरञ्जितदिङ्मुखः दीप्यमानमुखं भोजो दमयन्त्याः शिवप्रदः दुर्निरीक्ष्यो दृष्टमात्र दैत्यमण्डलनाशकः द्विजदानैकनिरतो द्विजाराधनतत्परः द्विजसर्वार्तिहारी च द्विजराजसमर्चितः द्विजदानैकचित्तश्च द्विजराजप्रियङ्करः द्विजो द्विजप्रियश्चैव द्विजराजेष्टदायकः द्विजरूपो द्विजश्रेष्ठो दोषदो दुःसहोऽपि च देवादिदेवो देवेशो देवराजसुपूजितः देवराजेष्टवरदो देवराजप्रियङ्करः देवादिवन्दितो दिव्य तनुर्देवशिखामणिः देवगानप्रियश्चैव देवदेशिकपुङ्गवः द्विजात्मजा समाराध्यो ध्येयो धर्मी धनुर्धरः धनुष्मान् धनदाता च धर्माधर्मविवर्जितः धर्मरूपो धनुर्दिव्यो धर्मशास्त्रात्मचेतनः धर्मराजप्रियकरो धर्मराजसुपूजितः धर्मराजेष्टवरदो धर्माभीष्टफलप्रदः नित्यतृप्तस्वभावश्च नित्यकर्मरतस्तथा निजपीडार्तिहारी च निजभक्तेष्टदायकः निर्मासदेहो नीलश्च निजस्तोत्रबहुप्रियः नलस्तोत्रप्रियश्चैव नलराजसुपूजितः नक्षत्रमण्डलगतो नमतां प्रियकारकः नित्यार्चितपदाम्भोजो निजाज्ञापरिपालकः नवग्रहवरो नीलवपुर्नलकरार्चितः नलप्रियानन्दितश्च नलक्षेत्रनिवासकः नलपाकप्रियश्चैव नलपद्भञ्जनक्षमः नलसर्वार्तिहारी च नलेनात्मार्थपूजितः निपाटवीनिवासश्च नलाभीष्टवरप्रदः नलतीर्थसकृतस्नान सर्वपीडानिवारकः नलेशदर्शनस्यासु साम्राज्यपदवीप्रदः नक्षत्ररास्यधिपश्च नीलध्वजविराजितः नित्ययोगरतश्चैव
नवरत्नविभूषितः नवधा भज्यदेहश्च नवीकृतजगत्त्रयः नवग्रहाधिपश्चैव नवाक्षरजपप्रियः नवात्मा नवचक्रात्मा नवतत्त्वाधिपस्तथा नवोदनप्रियश्चैव नवधान्यप्रियस्तथा निष्कण्टको निःस्पृहश्च निरपेक्षो निरामयः नागराजार्चितपदो नागराजप्रियङ्करः नागराजेष्टवरदो नागाभरणभूषितः नागेन्द्रगाननिरतो नानाभरणभूषितः नवमित्रस्वरूपश्च नानाश्चर्यविधायकः नानाद्वीपाधिकर्ता च नानालिपिसमावृतः नानारूपजगत्स्रष्टा नानारूपजनाश्रयः नानालोकाधिपश्चैव नानाभाषाप्रियस्तथा नानारूपाधिकारी च नवरत्नप्रियस्तथा नानाविचित्रवेषाढ्यो नानाचित्रविधायकः नीलजीमूतसङ्कासो नीलमेघसमप्रभः नीलाञ्जनचयप्रख्यो नीलवस्त्रधरप्रियः नीचभाषाप्रचारज्ञो नीचे स्वल्पफलप्रदः नानागमविधानज्ञो नानानृपसमावृतः नानावर्णकृतिश्चैव नानावर्णस्वरार्तवः नागलोकान्तवासी च नक्षत्रत्रयसंयुतः नभादिलोकसम्भूतो नामस्तोत्रबहुप्रियः नामपारायणप्रीतो नामार्चनवरप्रदः नामस्तोत्रैकचित्तश्च नानारोगार्तिभञ्जनः नवग्रहसमाराध्यो नवग्रहभयापहः नवग्रहसुसम्पूज्यो नानावेदसुरक्षकः नवग्रहाधिराजश्च नवग्रहजपप्रियः नवग्रहमयज्योतिर्नवग्रहवरप्रदः नवग्रहाणामधिपो नवग्रहसुपीडितः नवग्रहाधीश्वरश्च नवमाणिक्यशोभितः परमात्मा परब्रह्म परमैश्वर्यकारणः प्रपन्नभयहारी च प्रमत्तासुरशिक्षकः प्रासहस्तः पङ्गुपादः प्रकाशात्मा प्रतापवान् पावनः परिशुद्धात्मा पुत्रपौत्रप्रवर्धनः प्रसन्नात् सर्वसुखदः प्रसन्नेक्षण एव च प्रजापत्यः प्रियकरः प्रणतेप्सितराज्यदः प्रजानां जीवहेतुश्च प्राणिनां परिपालकः प्राणरूपी प्राणधारी प्रजानां हितकारकः प्राज्ञः प्रशान्तः प्रज्ञावान् प्रजारक्षणदीक्षितः प्राविश्रेण्यः प्राणकारी प्रसन्नोत्सववन्दितः प्रज्ञानिवासहेतुश्च पुरुषार्थैकसाधनः प्रजाकरः प्रातिकूल्यः पिङ्गलाक्षः प्रसन्नधीः प्रपञ्चात्मा प्रसविता पुराणपुरुषोत्तमः पुराणपुरुषश्चैव पुरुहूतः प्रपञ्चधृत् प्रतिष्ठितः प्रीतिकरः प्रियकारी प्रयोजनः प्रीतिमान् प्रवरस्तुत्यः पुरूरवसमर्चितः प्रपञ्चकारी पुण्यश्च पुरुहूतसमर्चितः पाण्डवादिषु संसेव्यः प्रणवः पुरुषार्थदः पयोदसमवर्णश्च पाण्डुपुत्रार्तिभञ्जनः पाण्डुपुत्रेष्टदाता च पाण्डवानां हितङ्करः पञ्चपाण्डवपुत्राणां सर्वाभीष्टफलप्रदः पञ्चपाण्डवपुत्राणां सर्वारिष्टनिवारकः पाण्डुपुत्राद्यर्चितश्च पूर्वजश्च प्रपञ्चभृत् परचक्रप्रभेदी च पाण्डवेषु वरप्रदः परब्रह्मस्वरूपश्च पराज्ञापरिवर्जितः परात्परः पासहन्ता परमाणुः प्रपञ्चकृत् पातङ्गी पुरुषाकारः परशम्भुसमुद्भवः प्रसन्नात् सर्वसुखदः प्रपञ्चोद्भवसम्भवः प्रसन्नः परमोदारः पराहङ्कारभञ्जनः परः परमकारुण्यः परब्रह्ममयस्तथा प्रपन्नभयहारी च प्रणतार्तिहरस्तथा प्रसादकृत्प्रपञ्चश्च पराशक्तिसमुद्भवः प्रधानपावनश्चैव प्रशान्तात्मा प्रभाकरः प्रपञ्चात्मा प्रपञ्चो पशमनः पृथिवीपतिः परशुरामसमाराध्यः परशुरामवरप्रदः परशुरामचिरञ्जीवी प्रदः परमपावनः
परमहंसस्वरूपश्च परमहंससुपूजितः पञ्चनक्षत्राधिपश्च पञ्चनक्षत्रसेवितः प्रपञ्चरक्षितश्चैव प्रपञ्चस्य भयङ्करः फलदानप्रियश्चैव फलहस्तः फलप्रदः फलाभिषेकप्रियश्च फल्गुनस्य वरप्रदः फुटच्छमिति पापौघः फल्गुनेन प्रपूजितः फणिराजप्रियश्चैव फुल्लाम्बुजविलोचनः बलिप्रियो बलिबभ्रुर्ब्रह्मविष्णवीशक्लेशकृत् ब्रह्मविष्णवीशरूपश्च ब्रह्मशक्रादिदुर्लभः वासदर्ष्ट्या प्रमेयाङ्गो बिभ्रत्कवचकुण्डलः बहुश्रुतो बहुमतिर्ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः बालार्कद्युतिमान् बालो बृहद्वक्षा बृहत्तनुः ब्रह्माण्डभेदकृच्चैव भक्तसर्वार्थसाधकः भव्यो भोक्ताभीतिकृच्च भक्तानुग्रहकारकः भीषणो भैक्षकारी च भूसुरादिसुपूजितः भोगभाग्यप्रदश्चैव भस्मीकृतजगत्त्रयः भयानुको भानुसूनुर्भूतिभूषितविग्रहः भास्वद्रतो भक्तिमतां सुलभो भ्रकुटीमुखः भवभूतगणः स्तुत्यो भूतसङ्घसमावृतः भ्राजिष्णुर्भगवान् भीमो भक्ताभीष्टवरप्रदः भवभक्तैकचित्तश्च भक्तिगीतस्तवोन्मुखः भूतसन्तोषकारी च भक्तानां चित्तशोधनः भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भूतिदो भूतिकृद्भोज्यो भूतात्मा भुवनेश्वरः मन्दो मन्दगतिश्चैव मासमेव प्रपूजितः मुचुकुन्दसमाराध्यो मुचुकुन्दवरप्रदः मुचुकुन्दार्चितपदो महारूपो महायशाः महाभोगी महायोगी महाकायो महाप्रभुः महेशो महेदैश्वर्यो मन्दारकुसुमप्रियः महाक्रतुर्महामानी महाधीरो महाजयः महावीरो महाशान्तो मण्डलस्थो महाद्युतिः महासुतो महोदारो महनीयो महोदयः मैथिलीवरदायी च मार्ताण्डस्य द्वितीयजः मैथिलीप्रार्थनाक्लिप्त दशकण्ठशिरोपहृत् मरामरहराराध्यो महेन्द्रादिसुरार्चितः महारथो महावेगो मणिरत्नविभूषितः मेषनीचो महाघोरो महाशौरिर्मनुप्रियः महादीर्घो महाग्रासो महादैश्वर्यदायकः महाशुष्को महारौद्रो मुक्तिमार्गप्रदर्शकः मकरकुम्भाधिपश्चैव मृकण्डुतनयार्चितः मन्त्राधिष्ठानरूपश्च मल्लिकाकुसुमप्रियः महामन्त्रस्वरूपश्च महायन्त्रस्थितस्तथा महाप्रकाशदिव्यात्मा महादेवप्रियस्तथा महाबलिसमाराध्यो महर्षिगणपूजितः मन्दचारी महामायी मासदानप्रियस्तथा मासोदनप्रीतचित्तो महाशक्तिर्महागुणः यशस्करो योगदाता यज्ञाङ्गोऽपि युगन्धरः योगी योग्यश्च याम्यश्च योगरूपी युगाधिपः यज्ञभृद्यजमानश्च योगो योगविदाम्बरः यक्षराक्षसवेताल कूष्माण्डादिप्रपूजितः यमप्रत्यधिदेवश्च युगपद्भोगदायकः योगप्रियो योगयुक्तो यज्ञरूपो युगान्तकृत् रघुवंशसमाराध्यो रौद्रो रौद्राकृतिस्तथा रघुनन्दनसल्लापो रघुप्रोक्तजपप्रियः रौद्ररूपी रथारूढो राघवेष्टवरप्रदः रथी रौद्राधिकारी च राघवेण समर्चितः रोषात् सर्वस्वहारी च राघवेण सुपूजितः राशिद्व्याधिपश्चैव रघुभिः परिपूजितः राज्यभूपाकरश्चैव राजराजेन्द्रवन्दितः रत्नकेयूरभूषाढ्यो रमानन्दनवन्दितः रघुपौरुषसन्तुष्टो रघुस्तोत्रबहुप्रियः रघुवंशनृपैः पूज्यो रणन्मञ्जीरनूपुरः रविनन्दनराजेन्द्रो
रघुवंशप्रियस्तथा लोहजप्रतिमादान प्रियो लावण्यविग्रहः लोकचूडामणिश्चैव लक्ष्मीवाणीस्तुतिप्रियः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकाध्यक्षो लोकवन्द्यो लक्ष्मणाग्रजपूजितः वेदवेद्यो वज्रदेहो वज्राङ्कुशधरस्तथा विश्ववन्द्यो विरूपाक्षो विमलाङ्गविराजितः विश्वस्थो वायसारूढो विशेषसुखकारकः विश्वरूपी विश्वगोप्ता विभावसुसुतस्तथा विप्रप्रियो विप्ररूपो विप्राराधनतत्परः विशालनेत्रो विशिखो विप्रदानबहुप्रियः विश्वसृष्टिसमुद्भूतो वैश्वानरसमुद्युतिः विष्णुर्विरञ्चिर्विश्वेशो विश्वकर्ता विशाम्पतिः विराडाधारचक्रस्थो विश्वभुग्विश्वभावनः विश्वव्यापारहेतुश्च वक्रक्रूरविवर्जितः विश्वोद्भवो विश्वकर्मा विश्वसृष्टिविनायकः विश्वमूलनिवासी च विश्वचित्रविधायकः विश्वाधारविलासी च व्यासेन कृतपूजितः विभीषणेष्टवरदो वञ्चितार्थप्रदायकः विभीषणसमाराध्यो विशेषसुखदायकः विषमव्ययाष्टजनमस्थो अप्येकादशफलप्रदः वासवात्मजसुप्रीतो वसुदो वासवार्चितः विश्वत्राणैकनिरतो वाङ्मनोतीतिविग्रहः विराणमन्दिरमूलस्थो वलीमुखसुखप्रदः विपासो विगतातङ्को विकल्पपरिवर्जितः वरिष्ठो वरदो वन्द्यो विचित्राङ्गो विरोचनः शुष्कोदरः शुक्लवपुः शान्तरूपी शनैश्चरः शूलीशरण्यः शान्तश्च शिवायामप्रियङ्करः शिवभक्तिमतां श्रेष्ठः शूलपाणिशुचिप्रियः श्रुतिस्मृतिपुराणज्ञः श्रुतिजालप्रबोधकः श्रुतिपारगसम्पूज्यः श्रुतिश्रवणलोलुपः श्रुत्यन्तर्गतमर्मज्ञः श्रुत्येष्टवरदायकः श्रुतिरूपः श्रुतिप्रीतः श्रुतीप्सितफलप्रदः शुचिश्रुतः शान्तमूर्तिः श्रुतिश्रवणकीर्तनः समीमूलनिवासी च समीकृतफलप्रदः समीकृतमहाघोरः शरणागतवत्सलः समीतरुस्वरूपश्च शिवमन्त्रज्ञमुक्तिदः शिवागमैकनिलयः शिवमन्त्रजपप्रियः समीपत्रप्रियश्चैव समीपर्णसमर्चितः शतोपनिषदस्तुत्यः शान्त्यादिगुणभूषितः शान्त्यादिषड्गुणोपेतः शङ्खवाद्यप्रियस्तथा श्यामरक्तसितज्योतिः शुद्धपञ्चाक्षरप्रियः श्रीहालस्य क्षेत्रवासी श्रीमान् शक्तिधरस्तथा षोडशद्वयसम्पूर्णलक्षणः षण्मुखप्रियः षड्गुणैश्वर्यसंयुक्तः षडङ्गावरणोज्ज्वलः षडक्षरस्वरूपश्च षट्चक्रोपरि संस्थितः षोडशी षोडशान्तश्च षट्शक्तिव्यक्तमूर्तिमान् षड्भावरहितश्चैव षडङ्गश्रुतिपारगः षट्कोणमध्यनिलयः षट्शास्त्रस्मृतिपारगः स्वर्णेन्द्रनीलमुकुटः सर्वाभीष्टप्रदायकः सर्वात्मा सर्वदोषघ्नः सर्वगर्वप्रभञ्जनः समस्तलोकाभयदः सर्वदोषाङ्गनाशकः समस्तभक्तसुखदः सर्वदोषनिवर्तकः सर्वनाशक्षमः सौम्यः सर्वकिलेशनिवारकः सर्वात्मा सर्वदातुष्टः सर्वपीडानिवारकः सर्वरूपी सर्वकर्मा सर्वज्ञः सर्वकारकः सुकृतिसुलभश्चैव सर्वाभीष्टफलप्रदः सूर्यात्मजः सदातुष्टः सूर्यवंशप्रदीपनः सप्तदीपाधिपश्चैव सुरासुरभयङ्करः सर्वसंक्षोभहारी च सर्वलोकहितङ्करः सर्वौदार्यस्वभावश्च सन्तोषात् सकलेष्टदः समस्तऋषिभिः स्तुत्यः समस्तगणपावृतः समस्तगणसंसेव्यः सर्वारिष्टविनाशनः सर्वसौख्यप्रदाता च सर्वव्याकुलनाशनः सर्वसंक्षोभहारी च
सर्वारिष्टफलप्रदः सर्वव्याधिप्रशमनः सर्वमृत्युनिवारकः सर्वानुकूलकारी च सौन्दर्यमृदुभासितः सौराष्ट्रदेशोद्भवश्च स्वक्षेत्रेष्टवरप्रदः सोमयाजिसमाराध्यः सीताभीष्टवरप्रदः सुखासनोपविष्टश्च सद्यः पीडानिवारकः सौदामणिसन्निभश्च सर्वानुलङ्घ्य शासनः सूर्यमण्डलसञ्चारी संहारास्त्रिनियोजितः सर्वलोकक्षयकरः सर्वारिष्टविधायकः सर्वव्याकुलकारी च सहस्रजपसुप्रियः सुखासनोपविष्टश्च संहारस्त्रप्रदर्शितः सर्वलङ्कारः संयुक्त कृष्णगोदानसुप्रियः सुप्रसन्नः सुरश्रेष्ठः सुघोषः सुगदः सुहृत् सिद्धार्थः सिद्धसङ्कल्पः सर्वज्ञः सर्वतः सुखी सुग्रीवः सुधृतिः सारः सुकुमारः सुलोचनः सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः हरिश्चन्द्रसमाराध्यो हेयोपादेयवर्जितः हरिश्चन्द्रेष्टवरदो हंसमन्त्रादिसंस्तुतः हंसवाहसमाराध्यो हंसवाहवरप्रदः हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः हिरण्यवर्णो हितकृत् धर्षदो हेमभूषणः हविर्होता हंसगतिर्हंसमन्त्रादिसंस्तुतः हनुमदर्चितपदो हलधृत्पूजितः सदा क्षेमदः क्षेमकृच्छेम्यः क्षेत्रज्ञः क्षामवर्जितः क्षुद्रघ्नः क्षान्तिदः क्षेमः चितिभूषः क्षमाश्रयः क्षमाधरः क्षयद्वारो नाम्नामष्टसहस्रकम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति तस्मात् सर्वप्रयत्नेन नियमेन जपेत् सुधी शनैश्चरसहस्रनामस्तोत्रं संपूर्णम्। प्रिय मित्रों, शनि सहस्त्रनाम स्तोत्र यदि आपकी शनि की दशा चल रही है, शनि की 7.5 है, शनि पीड़ा से पीड़ित हैं, तो भगवान शनि के इन 1000 नामों का आप नित्य पाठ करें अथवा श्रवण करें। आपको इससे बहुत ही लाभ प्राप्त होगा। यदि अभी तक आपने हमारे चैनल को सब्सक्राइब नहीं किया तो सब्सक्राइब कर लें, शेयर करें, लाइक करें। जय श्री राम।